कुल्याय च सरस्याय च नमो नादेयाय च वैशान्ताय च नमः गोप्याय च वट्याय च नमो वेद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वाद्याय च रेग्म्याय च नमो वातव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो रेवदाय च दूरेवदाय च नमो हन्त्रे च हनियसे च नमो ऋषेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः बाल्याय च बाल्याय च नमः प्रतरणाय च तरणाय च नमः तीर्थ्याय च कुल्याय च नमः जग्याय च वेण्याय च नमः चिगद्याय च प्रवाह्याय च नमः